श्री शत्रुंजय हनुमत कवच का विधान के साथ नियमित पाठ करने से प्रबल शत्रुओं के आतंक से रक्षा होती है। जो व्यक्ति शत्रु के भय से भयभीत हों, उन्हें पीपल के वृक्ष के नीचे बैठकर श्री शत्रुंजय हनुमत कवच का पाठ स्वयं करना चाहिए। ऐसा करने से समस्त शत्रुओं का विनाश हो जाता है। अथ श्री शत्रुंजय हनुमत्स्तोत्रम्। श्रीमन्तं हनुमन्तमार्तरिपुभित् भूभृत्तरुर्भ्राजितं चाल्पद्बालधिबन्धवैरिनिचयं चामीकराद्रिप्रभम् अष्टौ रक्तपिशङ्गनेत्रनलिनं भ्रूभङ्गमङ्गस्फुरत् प्रोद्यच्चण्डमयूखमण्डलमुखं दुःखापहं दुःखिनां कौपीनं कटिसूत्रमौञ्जजिनयुग् देहं विदेहात्मजा प्राणाधीशपदारविन्दनिरतं स्वान्तं कृतान्तं द्विषाम् ध्यात्वैवं समराङ्गणस्थितमथानीयस्वहृत्पङ्कजे सम्पूज्याखिलपूजनोक्तविधिना सम्प्रार्थयेत् प्रार्थितम्। हनुमन् अञ्जनीसूनो महाबलपराक्रम लोलल्लाङ्गूलपातेन ममारातीन् निपातय मर्कटाधिपमार्तण्ड मण्डलग्रासकारक लोलल्लाङ्गूलपातेन ममारातीन् निपातय अक्षयन्नपि पिङ्गाक्ष क्षितिशोकक्षयङ्कर लोलल्लाङ्गूलपातेन ममारातीन् निपातय रुद्रावतार संसार दुःखभारापहारक लोलल्लाङ्गूलपातेन ममारातीन् निपातय श्रीरामचरणाम्भोज मधुपायत मानस लोलल्लाङ्गूलपातेन ममारातीन् निपातय बालिकोदरदक्लान्त सुग्रीवोन्मोचन प्रभो लोलल्लाङ्गूलपातेन ममारातीन् निपातय सीताविरहवारीश मग्नसीतेश तारक लोलल्लाङ्गूलपातेन ममारातीन् निपातय रक्षो राजप्रतापाग्नि दह्यमान जगद्धन लोलल्लाङ्गूलपातेन ममारातीन् निपातय ग्रस्ताशेषजगत्स्वास्थ्य राक्षसाम्भोधिमन्दर लोलल्लाङ्गूलपातेन ममारातीन् निपातय पुच्छगुच्छस्फुरद्भूमि जगद्दग्धारिपत्तन लोलल्लाङ्गूलपातेन ममारातीन् निपातय जगन्मनो दुरुल्लङ्घ्य पारावारविलङ्घन लोलल्लाङ्गूलपातेन ममारातीन् निपातय स्मृतमात्रसमस्तेष्ट पूरकप्रणतप्रिय लोलल्लाङ्गूलपातेन ममारातीन् निपातय रात्रिञ्चरचमूराशि कर्तनैकविकर्तन लोलल्लाङ्गूलपातेन ममारातीन् निपातय जानकी जानकी जानी प्रेमपात्र परन्तप लोलल्लाङ्गूलपातेन ममारातीन् निपातय भीमादिकमहावीर वीरावेशावतारक लोलल्लाङ्गूलपातेन ममारातीन्निपातय। वैदेही विरहक्लान्त रामरोषैकविग्रह लोलल्लाङ्गूलपातेन ममारातीन्निपातय। वज्राङ्गनखदंष्ट्रेश वज्रिवज्रावगुण्ठन लोलल्लाङ्गूलपातेन ममारातीन्निपातय। अखर्वगर्वगन्धर्व पर्वतोद्भेदनस्वर लोलल्लाङ्गूलपातेन ममारातीन्निपातय। लक्ष्मणप्राणसन्त्राण त्राता तीक्ष्णकरान्वय लोलल्लाङ्गूलपातेन ममारातीन्निपातय। रामाधिविप्रयोगार्थ भरताद्यार्तिनाशन लोलल्लाङ्गूलपातेन ममारातीन्निपातय। द्रोणाचलसमुत्क्षेप समुत्क्षिप्तारिवैभव लोलल्लाङ्गूलपातेन ममारातीन्निपातय। सीताशीर्वादसम्पन्न समस्तावयवाक्षत लोलल्लाङ्गूलपातेन ममारातीन्निपातय। इत्येवमश्वत्थ।